प्रिय दर्शकाः नमस्काराः। अद्य अस्मत्समक्षं राजते कश्चन विशिष्टः युवा विद्वान् यः व्याकरणे अपि तथैव प्रवीणः साहित्ये अपि वस्तुतः असौ विद्वद्वरेण्यत्वं भजते। साम्प्रतं वयं वार्तां कुर्मः तावत् डॉक्टर प्रियव्रत मिश्रेण सह। नमो नमः, स्वागतं च। नमो नमः। नमो नमः। मम प्रथमः प्रश्नः यथा मया उक्तमेव यत् व्याकरणसाहित्ये साहित्यशास्त्रयोः वस्तुतः भवान् तत्र विशिष्टं श्रमं कृतवान्, नाम तत्र वयः अपि न्यूनमस्ति इति मन्ये अन्ये अपि प्रेरणां प्राप्नुयुः एतत् सर्वं तत्र ज्ञायम्। अहं प्रथमतः प्रष्टुकामः यत् व्याकरणसाहित्यशास्त्रयोः मध्ये यः अन्तः सम्बन्धः अस्ति तस्य वैशिष्ट्यं कथम् उपन्यस्येत् भवान् स्वानुभवपुरस्सरम्। नमो नमः। वस्तुतः व्याकरणसाहित्ययोः अविनाभावसम्बन्धो वर्तते। यतोहि विना व्याकरणं काव्यं न प्रसरति, विना काव्यं न व्याकरणस्य प्रयोजनं वर्तते। तस्मात् अनयोः तादात्म्यसम्बन्धः अस्ति। लक्ष्यलक्षणे व्याकरणम् इति वदन् भाष्यकारः अपि लक्षणं लक्ष्यम् एतत् उभयसमुदितमेव व्याकरणं भवति। लक्षणं च सूत्रं, लक्ष्यं च प्रयोगाः भवन्ति। एवं च व्याकरणस्य प्रयोगस्थलं तावत् काव्यं भवति, साहित्यं भवति। अतः कश्चन यदि सम्यक् व्याकरणं पठति, तत्रत्यान् विषयान् सम्यक् गर्भस्थीकरोति, तदानीमेव सम्यक् काव्यं रचयितुं शक्नोति। यतोहि कुत्र कः प्रयोगः कर्तव्यः, कथंकारं प्रत्ययानां प्रयोगः कर्तव्यः, कथंकारं यङ् यङ् लुगन्तानां प्रयोगः कर्तव्यः, सन्नन्तप्रयोगः कथं कर्तव्यः इति एतत् सर्वं यदा कश्चित् व्याकरणम् अधीत्य काव्यं रचयति, तदानीमेव तस्य काव्ये इतोपि सौष्ठवं समायाति। तस्मात् साहित्ये व्याकरणस्य अनिवार्यता तु नूनमेव वर्तते एव। कश्चित् साहित्यिकः व्याकरणम् अधीते चेद् एव सम्यक् काव्यं रचयितुं शक्नोति। कश्चित् वैयाकरणोऽपि तथैव यदि शास्त्रम् अधीत्य सम्यक् काव्यं रचयति चेत् तदानीमेव उदाहरणानां सम्यक् प्रयोगं कर्तुं सः शक्नुयात्। अतः अनयोः सम्यक् तादात्म्यसम्बन्धः एव अस्ति इति वक्तुं शक्यते। भवता तु श्लोकाः अपि रचिताः स्युः मन्ये तयोः सम्बन्धं द्योतयितुं। तर्हि तत्र विशिष्टं किमपि उदाहरणभूतं श्लोकं कमपि? एवं मम तद्दिशे इदानीमपि प्रयत्नः वरीवर्ति। अग्रेपि श्रमः भविष्यत्येव। अग्रे कौमुदी कुतूहलम् इति कश्चन ग्रन्थः मया रच्यमानः अस्ति। यथा कौमुदीस्थ उदाहरणानि स्वीकृत्य इदानीन्तनपरिस्थितिं, सामाजिकीं परिस्थितिम् आश्रित्य तत्र बहवः श्लोकाः अस्माभिः रचिताः। तत्र यथा समासप्रकरणे केशा केशी, दण्डा दण्डी, मुष्टी मुष्टी इति एतादृशाः प्रयोगाः सन्ति। तेषाम् उदाहरणानां काव्यकथंकारं प्रयोगः स्यादिति कश्चन श्लोकः अस्माभिः रचितः अहङ्कारशतकम् इति कस्मिंश्चित् ग्रन्थे। एवं स्वकीये एव ग्रन्थे स आद्यं शतकम् इति वक्तुं शक्नोमि मम। इतः प्रायशः दशभ्यः वर्षात् प्रागेव शतकं रचितम् आसीत्, PhD करणवेलायामेव। क्वचित् केशा केशी, क्वचिदपि च वाचा प्रहरते, क्वचित् दण्डा दण्डी, क्वचिदपि च जैम्यं वितनुते, क्वचित् मुष्टी मुष्टी, क्वचिदपि च धूर्तो विकृणुते। एषा सामाजिकी स्थितिः तत्र वर्ण्यते। एतादृशी स्थितिः इदानीं समाजे वर्तते। तथा जनानाम् अहमहमिकायां विहरते इति सर्वेपि जनाः इदानीम् अहमहमिकायां विहरन्ति। अतः एतादृशी स्थितिः अस्ति। अतः साक्षात् कौमुद्यादिषु यानि उदाहरणानि तत्र उपन्यस्तानि सन्ति तत् काव्यकथंकारं प्रयोगः स्यादिति अयं कश्चन इदं किञ्चित् उपलक्षणमात्रमेव। अस्तु, तत्र विशिष्टाः शब्दप्रयोगाः, नाम कथं केवलं सिद्धिः एव शिक्ष्यते अस्माभिः ये वैयाकरणं भवितुं तत्र इच्छन्ति। अस्तु, अहं तावत् ज्ञातुकामः यत् प्रियतद्धिताः दाक्षिणात्याः इति तत्र भणितिः अस्ति, प्रसिद्धिः अस्ति।
वस्तुतः भवान् तु तत्र दक्षिणप्रदेशे अपि तत्र भारते तत्र अधीतवान् पूर्वं कथमिव साम्प्रतम् इदानीं BHU इत्यत्र आगतवान् इदानीम् अत्र पाठयति तर्हि ईदृशम् अनुभवविशेषं संयोज्य यत् वस्तुतः संस्कृते क्षेत्रीयत्वं किमपि कथमपि नास्ति तथापि प्रियतद्धिता दाक्षिणात्यः इत्यादीनां कथं वचनप्रसिद्धिः एवमेव वस्तुतः संस्कृतं तु सार्वजनीना इयं भाषा अस्ति सार्वत्रिकी इयं भाषा वर्तते एव तथापि तत्तत् प्रदेशेषु तत्तत् प्रत्ययान्तानां प्रयोगाणां तथा सौविध्यं दृश्यते तथा भाष्ये तावत् पस्पशान्निके तावत् लौकिकेषु वैदिकेषु इति यदा वार्तिककृता उक्तं तदा लोके वेदे च इति वक्तव्ये पुनः लौकिकेषु वैदिकेषु इति किमर्थं तद्धितान्तम् उपयुज्यते इति प्रश्ने कृते सति प्रियतद्धिताः दाक्षिणात्याः इति वदन्ति तत्र छायाटीकायां तावत् वदति अनेन अनुमातुं शक्यते वार्तिककारः दाक्षिणात्यः आसीत् इति अतः तदेव बीजं यद् दक्षिणदेशे प्रायशः तद्धितान्तानां पदानां बहवो प्रयोगाः दृश्यन्ते तद्धितान्त प्रयोगे सति भाषायां सौष्ठवं चारुत्वं च आयाति यथा कश्चित् प्रयोगः अस्ति सौखशायनिकः सुखशयनं यः पृच्छति हाँ भवतां सुखशयनं जातं वा इति अहं पृष्टवान् अतः अहं सौखशायनिकः न भवान् सौखशायनिकः यः पृच्छति सः सौखशायनिकः सौस्नातिकः सुस्नातं भवतः जातं वा इति यः पृच्छति सः पृष्टा एव सस्नातिकः अतः यः उत्तरे तस्य किं पदं तस्य सः तद्विषये पृच्छतौ इति तत्र वार्तिके अस्ति यः पृष्टा तदर्थम् एतादृश एवं च कथनस्य अयम् अभिप्रायः यत् तद्धिते तथा वैशिष्ट्यम् अस्ति यद् भाषायाः यत् चारुत्वम् अस्ति भाषायाः यद् इतरासु भाषासु मन्ये एतादृशप्रयोगाः न दृश्येरन् परन्तु संस्कृतभाषायां तथा विशेषतः तद्धिते तावत् अतः तद्धितमूढाः वैयाकरण इत्यपि भणितिः दृश्यते यतोहि तद्धित अरण्यसदृशं भवति तत्र अण् ठग् इत्यादीनां प्रत्ययानां बहुषु अर्थेषु ते प्रत्ययाः प्रयुज्यन्ते अतः कुत्र कस्मिन् अर्थे अयं प्रत्ययः प्रयुक्तः इति कश्चित् सम्यक् यः व्याकरणम् अधीतवान् सः एव वक्तुं शक्नुयात् अतएव राष्ट्रीय एवमेव राष्ट्रीय इत्यत्र संस्कृतज्ञः तावत् ह्रस्व इकारान्वितं पदं प्रयुञ्जते तत्र हिन्द्यां तावत् राष्ट्रीय इति दीर्घ तत्र कः विशेषः नाम तत्र घ प्रत्ययः भवति इत्यादि राष्ट्रपारावारात् घखौ इति सूत्रम् उपन्यस्य तत्र वैशिष्ट्यं प्रतिपादयन्ति वैयाकरणं यद्यपि शब्दद्वयमेव साधयितुं शक्यं छ इति अधिकारेपि अस्ति इति कृत्वा छ प्रत्ययान्तमपि कर्तुं शक्नुमः परन्तु यतोहि राष्ट्रशब्दः तत्र उपन्यस्तसूत्र अतः तत्र तथा नैर्भर्यं वैयाकरणां नैर्भर्यं इकारयुक्तं पदं स्यादिति अस्तु बहु सम्यक् वयस्य अत्र भवदीयवचनोपन्यासेन मन्ये अस्मदीयाः येऽपि दर्शकाः ते सर्वे प्रेरिताः भवेयुः यत् कथमिव संस्कृतस्य गौरवं भवादृशः युवा तत्र वर्धयन् अस्ति इति तावत् पुनरपि अहम् अत्र भवते धन्यवादं समर्पयामि नमश्च करोमि अहमपि आनन्दम् अनुभवामि यद् भवादृशाः युवानः अत्र एतादृशकर्मणि निरताः सन्ति संस्कृतप्रचारे च बद्धदीक्षाः सन्ति तदर्थं भवतः गणाय च हार्दम् अभिनन्दनं हार्दाः साधुवादाश्च वितन्यन्ते।